स्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दकुमारसेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीशपूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः अष्टाविंशति नामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। स्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दकुमारसेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीशपूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः अष्टाविंशति नामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। स्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दकुमारसेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः
क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीशपूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः 28 नामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। स्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दकुमारसेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीशपूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः 28 नामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। स्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दकुमारसेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीशपूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः 28
मदीयानीति यः पठे प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत्। महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। स्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दकुमारसेनानी स्वामी शङ्करसम्भवः। गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः। शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः। शरजन्मागणाधीशपूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः। अष्टाविंशतिनामानि मदीयानीति यः पठे प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत्। महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। स्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दकुमारसेनानी स्वामी शङ्करसम्भवः। गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः। शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः। शरजन्मागणाधीशपूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः। अष्टाविंशतिनामानि मदीयानीति यः पठे प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत्। महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। ॐ
योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दकुमारसेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीशपूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः 28 नामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। स्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दकुमारसेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीशपूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः 28 नामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्रीरुद्रयामले प्रज्ञाविवर्धनाख्यं श्रीमत्कार्तिकेयस्तोत्रम् सम्पूर्णम्।